गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम्। ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्। श्रीमहागणाधिपतये नमः। अस्य श्रीरुद्रस्य प्रश्नस्य अघोर ऋषिः अनुष्टुप् छन्दः सङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषः स एष रुद्रो देवता। अग्निक्रतुजरमायामिष्टकायागुंसतरुद्रीये जपाभिषेके विनियोगः। नमः शम्भवे च। अग्निहोत्रात्मने अङ्गुष्ठाभ्याम् नमः। मयो भवे च। दर्शपूर्णमासात्मने तर्जनेभ्याम् नमः। नमः शङ्कराय च। चातुर्मास्यात्मने मध्यमाभ्याम् नमः। मयस्कराय च। निरूढपशुबन्धात्मने अनामिकाभ्याम् नमः। नमः शिवाय च। ज्योतिष्टोमात्मने कनिष्ठिकाभ्याम् नमः। शिवतराय च। सर्वकृत्वात्मने करतलकरपृष्ठाभ्याम् नमः। नमः शम्भवे च। अग्निहोत्रात्मने हृदयाय नमः। मयो भवे च। दर्शपूर्णमासात्मने शिरसे स्वाहा। नमः शङ्कराय च। चातुर्मास्यात्मने शिखायै वषट्। मयस्कराय च। निरूढपशुबन्धात्मने कवचाय हुम्। नमः शिवाय च। ज्योतिष्टोमात्मने नेत्रत्रयाय वौषट्। शिवतराय च। सर्वकृत्वात्मने हस्ताय फट्। भूर्भुवस्सुवरोमिति दिग्बन्धः। ध्यानम् आपाताळनभस्तरान्तभुवन ब्रह्माण्डमाविस्फुरत् ज्योतिष्फाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्तामृतैः हस्तोकाप्लुतमेकमीशमनिशम् रुद्रानुवाकान् जपन् ध्यायेदीक्षितसिद्धये ध्रुवपदम् विप्रोऽभिषिञ्चेत् शिवम्। ब्रह्माण्डव्याप्तदेहाभसितहिमरुचा भासमाना भुजङ्गैः कण्ठे कालाः कपर्दाः कलितशशिकलाश्चण्डकोदण्डहस्ताः त्र्यक्षा रुद्राक्षमाला सुललितवपुषः शाम्भवामूर्तिभेदाः रुद्राश्री रुद्रसूक्तप्रकटितविभवानः प्रयच्छन्तु सौख्यम्। ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यव उतो धैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः। या तैषः शिवतमा शिवम् बभूवते धनुः। शिवा च रव्या यातभतया न रुद्रमृडया। या ते रुद्रशिवा धनुरघोरा पापकाशिनी। त्वया नस्तनुभाषन्तमया गिरिशन्ताभिचाकशीः। यामिषम् गिरिशन्तहस्ते बिभर्ष्यस्तवे। शिवाङ्गिरित्रताम् कुरुमाहि पुंसीः पुरुषम् जगत्। शिवेन वचसा त्वा गिरिशाच्छावदामसि। यथा नः सर्वमिज्जगदयक्ष्मकुम् सुमना असत्। अध्यवोचदधिभक्ता प्रथमो दैव्याभिषक्। अहीगुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः। असंयस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः। ये चेमागुम् रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशागुम् हेणयीमहे। असंयोभसर्पति नीलग्रीभो विलोहितः। उतैनम् गोपा अदृशन्नदृशन्नुदहार्यः। उतैनम् विश्वा भूतानि सदृष्टो मृडयादिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे। अधो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः। प्रमञ्चधन्वनस्त्वमुभयोरात्मयोर्जाम्। याश्च देहस्त इषवः पराता भगवो वप। दधत्यधनुष्वगम् सहस्राक्षसितेषु धे। निशील्य शय्यानाम् मुखा शिवो नः सुमना भव। विज्यन्धनः कपर्दिनो विशल्यो बाणवागुम् हुता। अनेषन्धस्येषव आभुरस्य निषङ्गधिः। या ते हेतिर्मीढुष्टमहस्ते बभूव ते धनुः। तयास्मानुविश्वतस्त्वमयक्ष्मया परिभुज। नमस्ते अस्मायुधायानातताय धृष्णवे। उभाभ्यामुदते नमो बाहुभ्याम् तव धन्वने। परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अथो ययुधिस्वभारे अस्मन्निधेहितम्। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे सेनान्ये दिशाम् च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पतये नमो नमः सस्पिञ्जराय त्रिषीमते पथीनाम् पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानाम् पतये नमो नमो हरिके।